बन्धुभिनां च निस्वनैः प्रययौ पुरुषव्याघ्रस् तां पुरीं हर्म्यमालिनीं तदृशुस्ते समायान्तं राघवं सपुरःसरं विराजमानं वपुषा रथेनातिरथं तदा ते वर्धयित्वा काकुत्स्थं रामेण प्रतिनन्दिताः अनुजग्मुरुमहात्मानं भ्रातृभिः परिवारितम् अमात्यैर्ब्राह्मणैश्चैव तथा प्रकृतिभिर्वृतः श्रिया विरुरुचे रामो नक्षत्रैरिव चन्द्रमाः सपुरोगामिभिस्तूर्यैस्तालस्वस्तिकपाणिभिः प्रव्याहरद्भिर्मुदितैर्मङ्गलानि ययौ वृता अक्षतं जातरूपं च गावः कन्यास्तथा द्विजाः नरामोदकहस्ताश्च रामस्य पुरतो ययुः सख्यं च रामः सुग्रीवे प्रभावं चानिलात्मजे वानराणां च तत्कर्म राक्षसानां च तद्बलं विभीषणस्य संयोगम् आचचक्षेधमन्त्रिणां श्रुत्वा दुःस्वयं जग्मुः अयोध्यापुरवासिनः इतिमान् एतदाख्याय रामो वानरसंवृता हृष्टपुष्टजनाकीर्णाम् अयोध्यां प्रविवेशः ततो ह्यभ्युच्छ्रयन् पौराः पताकास्ते गृहे गृहे इक्ष्वाकाद्युषितं रम्यम् आससाद पितुर्गृहं तथा ब्रवीद्राजसुतो भरतं धर्मिणां वरम् अर्थोपहितया वाचा मधुरं रघुनन्दनं पितुर्भवनमासाद्य प्रविश्य च महात्मनां कौसल्यां च सुमित्रां च कैकेयीमभिवाद्य च यच्च मद्भवनं श्रेष्ठं साशोकवनितं महत् मुक्ता वैडूर्यसङ्कीर्णं सुग्रीवाय निवेदय तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमां प्राणौ गृहीत्वा सुग्रीवं प्रविवेशतमालयं ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विविशुः क्षिप्रं शत्रुघ्नेन प्रचोदिताः उवाच च महातेजः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो सौवर्णान् वानरेन्द्राणां चतुर्णां चतुरो घटान् तदौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् तथा प्रत्यूषसमये चतुर्णां सागराम्भसां पूर्णैर्घटैः प्रतीक्ष्यध्वं तथा कुरुतवानराः एवमुक्ता महात्मानो वानरा वारणोपमाः उक्ते दुर्गगनं शीघ्रं गरुडा इव शीघ्रगाः जाम्बवांश्च हनूमांश्च वेगदर्शी च वानरः वृषभश्चैव कलशात् जलपूर्णानथानयन् नदीशतानां पञ्चानां जलं कुम्भेन चाहरन् पूर्वात् समुद्रात् कलशं जलपूर्णमथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितं वृषभो दक्षिणात् पूर्णं समुद्रात् जलमाहरत् रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटं गवयः पश्चिमात्तोऽयम् आजहार महार्णवात् रत्नकुम्भेन महता शीतं मारुतविक्रमः उत्तरात् च जलं शीघ्रं गरुडानिलविक्रमः आजहार सधर्मात्मा नलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैरानीतं प्रेक्ष्य तज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च निवेदयत् ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतं न्यवेशयत् वसिष्ठो वामदेवश्च जाबालिरथकाश्यपः कात्यायनस्वयज्ञश्च गौतमो विजयस्तथा अभ्यषिञ्चन्दरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतं न्यवेशयत् वसिष्ठो वामदेवश्च जाबालिरथकाश्यपः कात्यायनस्वयज्ञश्च गौतमो विजयस्तथा अभ्यषिञ्चन्दरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा ऋत्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तथा योधैश्चैवाभ्यषिञ्चंस्ते सम्प्रहृष्टाः सनैगमैः सर्वौषधिरसैर्दिव्यैः दैवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः छत्रं दुदस्य जग्राह शत्रुघ्नः पाण्डुरं शुभं श्वेतं च बालव्यजनं सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्कासं राक्षसेन्द्रो विभीषणां मालां ज्वलन्तीं वपुषा
काञ्चनीं शतपुष्करां राघवाय ददौ वायुर्वासवेन प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितं मुक्ताहारं नरेन्द्राय ददौ शक्रप्रचोदितः जगुर्देव गन्धर्वा मृदुश्चाप्सरो गणाः अभिषेके तदर्हस्य तदा रामस्य धीमता भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवु राघवोत्सवे सहस्रशतमस्वानां धेनूनां च गवां तथा ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभ 30,000,000 ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महाराणि च राघवः अर्करश्मिप्रतीकासां काञ्चनीं मणिविग्रह सुग्रीवाय स्रजं दिव्यां प्रायत्सन्मनुजर्षभ वैडूर्यमणिचित्रे च वज्ररत्नविभूषिते बालिपुत्राय धृतिमानङ्गदाय अङ्गदे ददौ मणिप्रवरजुष्टं च मुक्ताहारमनुत्तमं सीतायै प्रददौ रामश्चन्द्ररश्मिसमप्रभम् अरजे वाससी दिव्ये शुभान्याभरणानि च अवेक्ष्यमाणा वैदेही प्रददौ वायुसूनवे अवमुच्यात्मनः कण्ठात् आहारं जनकनन्दिनी अवैक्षत हरीं सर्वान् भर्तारं च मुहुर्मुहुः तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजां तदेहि सुभगे हारं यस्य तुष्टासि भामिनी पौरुषं विक्रमो बुद्धिर्यस्मिन्नेतानि सर्वशः ददौ च वायुपुत्राय तं हारमसिते क्षणा हनुमांस्तेन हारेण शुशुभे वानरर्षभा चन्द्रांशु च गौरेण श्वेताभ्रेण यथा चलः ततो द्विविधमैन्दाभ्यां नीलाय च परन्तप सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपा सर्ववानरवृद्धाश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैव यथार्हं प्रतिपूजिताः विभीषणोऽथ सुग्रीवो हनुमान् जाम्बवांस्तथा सर्ववानरमुख्याश्च रामेणाकृष्टकर्मणा यथार्हं पूजिताः सर्वैः कामैरत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेव यथागतं नत्वा सर्वे महात्मानं तस्ते प्लवकर्षभाः विसृष्टाः पार्थिवेन्द्रेण किष्किन्धामभ्युपागमन् सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणां स्वराज्यमखिलं शासन् निहतारिर्महायशाः राघवः परमोदारः सशास परया मुदा उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलम् आतिष्ठ धर्मज्ञमया सहेम तां पूर्वराजाद्युषितां बलेन तुल्यं मया त्वं पितृभिः धृताया तां यौवराज्ये धुरमुद्वहस्व सर्वात्मना पर्यनुनीयमानो यदा न सौमित्री उपैति योगम् नियुज्यमानोऽपि स यौवराज्ये ततोऽभ्यषिञ्चत् भरतं महात्मा पौण्डरीकाश्वमेधाभ्यां वाजपेयेन चासकृत् अन्यैश्च विविधैर्यज्ञैः प्रयजत् पार्थिवर्षभा राज्यं 10,000 प्राप्य वर्षाणि राघव शताश्वमेधानाजह्रे सदस्वान् भूरि दक्षिणान् आजानुलम्बबाहुश्च महोरस्महास्कन्धः प्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपालयत् राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ईजे बहुविधैर्यज्ञैः ससुहृद्ज्ञातिबान्धवा न पर्यदेवन् विधवा न च व्यालकृतं भयं न व्याधिजं भयं वापि रामे राज्यं प्रशासति हृदस्युरभवल्लोको नानर्थः कञ्चिदस्पृशत् अचस्मवृद्धा बालानां प्रेतकार्याणि कुर्वते सर्वं मुदितमेवासीत् सर्वो धर्मपरोऽभवत् राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् आसन् वर्षसहस्राणि तदा पुत्रसहस्रिणां विरामया विशोकाश्च रामे राज्यं प्रशासति रामो रामो राम इति प्रजानामभवन् कथाः रामभूतं जगदभूद् रामे राज्यं प्रशासति नित्यपुष्पा नित्यफलास्तरवः स्कन्धविस्तृताः
काले वर्षी च पर्जन्यः सुखस्पर्शश्च मारुता ब्राह्मणा क्षत्रिया वैश्याः शूद्रा लोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते पुष्टाः स्वैरेव कर्मभिः आसन् प्रजाधर्मरता रामे सा सतिनानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् धन्यं यशस्यमायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतं यः पठेत् शृणुयाल्लोके नरः पापाद् विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनं महीं विजयते राजा विपुंसाप्यधितिष्ठति राघवेण यथा माता सुमित्रा लक्ष्मणेन च भरतेनेव कैकेयी जीवपुत्रास्तथा स्त्रियः श्रुत्वा रामायणमिदं दीर्घमायुश्च विन्दति रामस्य विजयं चैव सर्वमत्विष्टकर्मणः शृणोत्यैदं काव्यमार्षं वाल्मीकिना कृतं श्रद्दधानोजितक्रोधो दुर्गाण्यतितरत्यसौ समागमं प्रवासान्ते लभते चापि बान्धवैः प्रार्थितांस वरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वतां विनायकाश्च शाम्यन्ति गृहे तिष्ठति यस्य वै तिष्ठन्ति यस्य वै विजयेत महीं राजा प्रवासी स्वस्तिमान् व्रजेत् स्त्रियो रजस्वलाः श्रुत्वा पुत्रान् सूयुरनुत्तमान् पूजयंश्च पठंश्चेमम् इतिहासं पुरातनं सर्वपापात् प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यं श्रोतव्यं क्षत्रियैर्द्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः रामायणमिदं कृत्स्नं शृण्वतः पठतः सदा प्रीयते सततं रामः स हि विष्णुः सनातनः आदिदेवो महाबाहुर्हरिर्नारायणः प्रभुः कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्याः सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्थं प्राप्नोति सर्वां भुविचार्थसिद्धिं कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्याः सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्थं प्राप्नोति सर्वां भुविचार्थसिद्धिम् आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं सुखं च श्रोतव्यमेतन्यमेन सद्भिराख्यान मोजस्करमूर्धिकामैः आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं सुखं च श्रोतव्यमेतन्यमेन सद्भिः आख्यानमोजस्करमूर्धिकामैः एवमेतत् पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरतविश्रब्धं बलं विष्णोः प्रवर्धताम् देवाश्च सर्वे तुष्यन्ति ग्रहणात् श्रवणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य क्षेमां संहितां ऋषिणा कृतां लेखयन्तीह च नरास्तेषां वासस्त्रिविष्टपे एवमेतत् पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरतविश्रब्धं बलं विष्णोः प्रवर्धतां देवाश्च सर्वे तुष्यन्ति ग्रहणात् श्रवणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये चेमां संहितां ऋषिणा कृतां लेखयन्तीह च नरास्तेषां वासस्त्रिविष्टपे इत्यार्षे श्रीमद् रामायणे आदिकाव्ये वाल्मीकीये चतुर्विंशत्सहस्रिकायां संहितायां युद्धकाण्डे श्रीरामपट्टाभिषेको नाम 31उत्तरशततमः सर्गः युद्धकाण्डः समाप्तः। स्वस्ति आपदामुपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं धर्मात्मा सत्यसन्धश्च दामोदासरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरैनं जहि रावणिं। बोल श्री सीतारामचंद्र भगवान को जय। भवन पुत्र हनुमान जी महाराज को जय। भाष्यकार रामानुज स्वामी जी महाराज को जय। श्री वरवरम स्वामी जी महाराज को श्री गंडकी महारानी को आज आनंद को श्री रामायण महोत्सव को जय जय श्रीमन्नारायण।